सामवेदस्य सामान्य परिचय पाठ्यते। शास्त्री प्रतिष्ठा तृतीय खंडम अनिवार्य प्रथम पत्रम संस्कृत वाङ्मयस्य इतिहासः। सामवेदस्य सामान्य परिचय। सामवेदे गायनस्य प्रधानता अस्ति। सामवेदस्यार्थो अस्ति गानम वा गीति। अस्य व्याख्या अस्ति समयति संतोषयति देवान् अनेन इति सामन। उद्गाता सामवेदस्य ऋत्विक् अस्ति। यज्ञानुष्ठानस्यावसरे ऋषयः सामवेदं गायन्ति। यज्ञे उद्गाता सामवेदस्य स्तुतिपरकवाण्या देवान् प्रीणयति। अस्य वेदस्य ऋषिरस्ति सूर्यः। अस्य उपवेदो अस्ति गन्धर्ववेदः। अस्य उपवेदो अस्ति गन्धर्ववेदः। सामवेदस्य उपवेदो अस्ति सामवेदस्य उपवेदो अस्ति गन्धर्ववेदः। सहस्र शाखावशात् वेदोऽयं सहस्रवर्मा सामवेदः कथ्यते। वेदे अस्मिन् मंत्राणां संख्या 5,000,000 अस्ति। अस्य वेदस्य स्वमन्त्रा सन्ति 5,000,000। अस्य वेदस्य द्वौ प्रमुखौ भागौ स्तः। द्वौ प्रमुखौ भागौ स्तः। सामवेदस्य द्वौ प्रमुखौ भागौ स्तः। आर्चिकः गानम। आर्चिकः गानम।
आर्चिको अर्थो अस्ति ऋक् समूहः। आर्चिको अपि द्विधा विभज्यते। आर्चिको अपि द्विधा विभज्यते। पूर्वार्चिकः उत्तरार्चिकः। पूर्वार्चिकः एव छन्दः छन्दसि छन्दासिका चेति त्रिभिरपि नाम भीरभि धीयते। विषयानुसारमयं चतुर्धा विभज्यते। आग्नेय पर्व, ऐन्द्र पर्व, पवमान पर्व, आरण्यकं चेति। पूर्वार्चिकस्य षट् प्रपाठका सन्ति। पूर्वार्चिकस्य कति प्रपाठका सन्ति? पूर्वार्चिकस्य षट् प्रपाठका सन्ति। उत्तरार्चिकस्य 9 च। सम्प्रति सामवेदस्य तिस्रः शाखा समुपलभ्यन्ते। कौथुम शाखा, राणायनीय शाखा, जैमिनीय शाखा च। सामवेदस्य सम्बद्धा अष्ट ब्राह्मण ग्रंथा सन्ति। येषां विवेचनं सायनेन कृतम्। अस्य वेदस्य उपनिषद ग्रंथो स्तः केनोपनिषद, छान्दोग्योपनिषद च। पुनश्च अस्य आरण्यके स्तः तवलकारारण्यकं, छान्दोग्यारण्यकं। अश्चत्वारि स्रोतसूत्राणि यथा आर्षेय कल्पसूत्रम, लाट्यायन स्रोतसूत्रम, द्राह्यायन स्रोतसूत्रम, जैमिनीय स्रोतसूत्रम। त्रीणि गृहसूत्राणि यथा गोभिर्गृहसूत्रम, खदिर्गृहसूत्रम, जैमिनीय गृहसूत्रम च सन्ति। सामवेदो वस्तुतः गीत्यात्मको वेदो अस्ति। अस्मिन् सामगानस्य पद्धतेः निरूपणं वर्तते। पंचविध सूत्रानुसारं सामगानस्य पंच विभागाः भवन्ति। पंच विभागाः भवन्ति। कति विभागाः भवन्ति? पंच विभागाः भवन्ति। पंचविध सूत्रानुसारं पंचविध सूत्रानुसारं साम गानस्य पंच विभागाः भवन्ति। प्रस्तावः, उद्गीतः, प्रतिहारः,
उपद्रवः निधनम् पंचविध सूत्रानुसारं सामगानस्य पंच विभागाः सन्ति प्रस्तावः उद्गीतः प्रतिहारः उपद्रवः निधनम् साम मंत्रा चतुर्धा विभज्यन्ते ग्राम गानम आरण्य गानम उह गानम उह्य गानम च ग्राम गानम वे गानम वा प्रकृति गानम कथ्यते आरण्य गानम रहस्य गानम च साम गाने संगीतानुकूलम यत् शाब्दिक परिवर्तनं क्रियते तत् साम विकारः कथ्यते अस्य षट् प्रकाराः सन्ति विकारः विश्लेषणं विकर्षणम् अभ्यासः विरामः स्तोमश्च सामवेदागत मंत्राणां सप्त स्वराः गीयन्ति सामवेदे वेदे कर्मण्यतायाः प्रशंसा अस्ति यथा अदाभ्यः पूरयेता विषामग्निर्मानुषी नाम तूर्णिरथ सदा नवः उत्नो गोखानी धीयमस्वसां वाजशामुत नवत कृनु च्युतये लोक मंगल कामना सामवेदे दरिदृश्यते स्वस्ति न इंद्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पति दधातु सामवेदस्य निम्नांकिते मंत्रे लोकहितं विद्यमानं यथा सन्नो देवीर्धिष्ठये सन्नो भवन्तु पीतये संयोरभि श्रवन्तु नः सामवेदस्य सूक्तयः अस्मान् सत्कर्म प्रति प्रेरयति शिक्षयति च संदर्भे अस्मिन् कतिपयाः सूक्तयः प्रस्तूयन्ते यथा भद्राउत प्रशस्तयः वीरक्षोभि मृधोजहि जीवा ज्योतिर्षीमहि मनव अधिपमानः राजा मेधावियं तिरिक्षेन यातवे यते पुरंधी जनय सामवेदे परोपकार ज्ञान विज्ञान भक्ति भाव सत्य व्यवहार सद्गति आत्मसुधार प्रभृति नामपि वर्णनं विद्यते एवं सामवेदो भारतीय संगीतस्य उत्सो अस्ति अस्य वेदस्य महत्त्वं श्री कृष्णेन स्वीकृतं यतो हि तेन निगदितं वेदानां सामवेदोऽस्मिन्।